रामस्तेषां देवस्तेषां गुरुस्तेषां पराभवः तेषां देवरस्यामो हृदयस्थो जनार्दनः आमदामहर्तारं सर्वसम्पदां लोकानां श्रीरामं भोजो भोजरामजहं सर्वमङ्गलाङ्गल्ये सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्री लक्ष्मी नारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः ऋषिवृन्दाभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो महाजनेभ्यो नमो नमः अयं मुहूर्तस्य मुहूर्तमस्तु तिष्ठन्तो भूतपिशाचाः एते भूतभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे అందరూ కూడా ప్రాణాయామం చేయండి దేవి గాయత్రీ ఛంద ప్రాణాయామే వినియోగః మమ అనుకోండి उपातदुर्दक्षे द्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभार्धशोभने मुहूर्ते श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यदेशे सुवर्करासेन प्रसन्नाञ्जनेयस्वामिदेवतासन्निधौ कल्याणमण्डपे समस्त देवता गो ब्राह्मण हरिहर गुरुशरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाख मासे कृष्णपक्षे एकादश्यां तिथौ सौम्यवासरे शुभयोगे शुभकरण एवं विशेष विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं अस्मिन्